Hare Krishna, we are learning Narasimha Stotram. We will learn verse number 20 onwards today. All of you repeat after me. Namostu Namostu Vishnave Vishnave Tasmai Tasmai Yasyabhinnam Yasyabhinnam Idam Jagat Idam Jagat Yeyasa Deyasa Deyaha में ओह साइलेंट हो जाएगा. धेयस Deyasa जगताम Jagatam आद्यः Adyah स प्रसीदतु Saprasidatu मे व्ययः. Mevyayah नमोस्तु विष्णवे तस्मै Namaste tu Vishnave Tasmai नमोस्तु विष्णवे तस्मै Namostu Vishnave Tasmai यस्याभिन्नम् इदं जगत् Yasyabhinnam Jagat ध्येयस जगताम् आद्यः Deyasa Jagatam Adyah स प्रसीदतु मे व्ययः. Saprasidatu Mevyayah नमोस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् Namostu Vishnave Tasmai Yasyabhinnamidam Jagat ध्येयस जगताम् आद्यः स प्रसीदतु मे व्ययः. Deyasa Jagatam Adyah Saprasidatu Mevyayah It is na sa nahi hai, sa hai, sa. Don't elongate. पूरा श्लोक. नमोस्तु विष्णवे तस्मै यस्याभिन्नम् इदं जगत् ध्येयस जगता आद्यः स प्रसीदतु मे व्ययः. Namostu Vishnave Yasyabhinnamidam Jagat Deyasa Jagatam Adyah Prasidatu Mevyayah. Translation. Salutations to that Vishnu for whom this world is non-different one with him. May he, the primal object of all meditation, the eternal one, be pleased with me. Wonderful prayer by Prahlad. So let us chant it. Namostu Vishnave Tasmai Namostu Vishnave Tasmai Namostu Vishnave Tasmai Yasyabhinnam idam jagat Yasyabhinnam idam jagat Yasyabhinnam idam jagat Yasyabhinnam idam jagat Hare Krishna. Hare Krishna, Prabhuji. Can you hear now? Yes. Yes, Abhi. So there has been some network issues also.
So issues everywhere. Deya sa jagatam adyaha. Deya sa jagatam adyayah. Deya sa jagatam adyaha. Deya sa jagatam adyah. Sa prasidatu me vyayaha. Prasidatu me vyayah. Sa prasidatu me vyayaha. Sa prasidatu me vyayah. Namostu Vishnave tasmai yasya bhinnam idam jagat. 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 Deya sa jagatam adyaha sa prasidatu me vyayaha. Deya sa jagatam adyah prasidatu me vyayah. Deya sa jagatam adyaha sa prasidatu me vyayaha. Deya sa jagatam adyah prasidatu me vyayah. Pura shlok. Namaste Vishnave tasmai yasya bhinnam idam jagat. Deya sa jagatam adyaha sa prasidatu me vyayaha. नमोस्तु विष्णवे तस्मै यस्या भिन्नमिदं जगत् तेयः स जगतामाद्य प्रसीदतु मे व्यय अव्ययः ऐसा खुलाना नहीं शब्द को. ओके. नमोस्तु विष्णवे तस्मै यस्या भिन्नम इदं जगत् ध्येय स जगताम् आद्यः स प्रसीदतु मे व्ययः. नमोस्तु विष्णवे तस्मै यस्या भिन्नमिदं जगत् तेयः स जगतामाद्यः स प्रसीदतु मे व्ययः. Verse number 21. यतो यत्रोतं यत्रोतं एतत् एतत् प्रोतं च प्रोतं च विश्वम् विश्वम् अक्षर अक्षर सम्यके सम्यके आधारभूत आधारभूत सर्वस्य सर्वस्य स प्रसीदतु प्रसीदतु मे हरिः. मे हरिः. यत्रोतं एतत् प्रोतं च विश्वम् अक्षर सम्य. आई एम सॉरी, वर्ड बाय वर्ड जानते. यत्रोतं एतत् प्रोतं च विश्वम् अक्षर सम्यके विश्वम् अक्षर सम्यके आधारभूत सर्वस्य आधारभूत सर्वस्य स प्रसीदतु मे हरिः. प्रसीदतु मे हरिः.
हरि नहीं, हरि ही ऐसा बोलो। ओके। हरि यत्रोतम ये तत्प्रोतम च विश्वम अक्षर सम्यके। यत्रोतं एतत् प्रोतं च विश्वम् यत्रोत्मेतत्प्रोक्तं च अक्षरसम्यके। विश्वमक्षरं सम्यके। आधारभूत सर्वस्य स प्रसीदतु मे हरिः। आधारभूत आधारभूत सर्वस्य सर्वस्य सप्रसीदतु मे प्रसीदतु हरिः। मे हरिः। यत्रोतम एतत् प्रोतम च विश्वम अक्षर सम्यके आधारभूत सर्वस्य स प्रसीदतु मे हरिः। यत्रोतं एतत् प्रोतं च विश्वम् अक्षरसम्यके विश्वमक्षरसम्यके आधारभूत सर्वस्य आधारभूत सर्वस्य सप्रसीदतु मे हरिः। सप्रसीदतु मे हरिः। Translation. May Hari, the support of all, in whom the whole imperishable and indestructible universe is woven like the threads in a cloth, grant me his grace. Yatrotam yetat protam cha यत्रोतं एतत् प्रोतं च यत्रोतमेतत् प्रोतं च यत्रोतं एतत् प्रोतं च विश्वम् अक्षर सम्यके विश्वम् अक्षरसम्यके। विश्वम् अक्षर सम्यके विश्वम् अक्षरसम्यके आधारभूत सर्वस्य आधारभूत सर्वस्य आधारभूत सर्वस्य आधारभूत सर्वस्य स प्रसीदतु मे हरिः। सा प्रसीदतु मे हरिः। स प्रसीदतु मे हरिः। सा प्रसीदतु मे हरिः। यत्रोतं एतत् प्रोतं च विश्वम् अक्षर सम्यके यत्रोतं एतत् प्रोतं च विश्वम् अक्षरसम्यके यत्रोतमेतत् प्रोतं च विश्वम् अक्षर सम्यके यत्रोतं एतत् प्रोतं च विश्वम् अक्षरसम्यके आधारभूत सर्वस्य स प्रसीदतु मे हरिः। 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 Entire shloka. यत्रोतमेतत् प्रोतं च विश्वम् अक्षर सम्यके आधारभूत सर्वस्य स प्रसीदतु मे हरिः। यत्रोतं एतत् प्रोतं च विश्वम् अक्षरसम्यके आधारभूत सर्वस्य स प्रसीदतु मे हरिः। यत्रोतमेतत् प्रोतं च विश्वम् अक्षर सम्यके आधारभूत सर्वस्य स प्रसीदतु मे हरिः।
यत्रोक्तं एतत्प्रोक्तं च विश्वम् अक्षरसंज्ञके आधारभूतसर्वस्य प्रसीदतु मे हरिः। प्रसीदतु मे हरिः। Verse number 22. Om Namo Om Namo ॐ नमो Vishnave विष्णवे Tasmai तस्मै Namastasmai नमस्तस्मै Puna Punaha पुनः Yatra Sarvam यत्र सर्वं Yatas Sarvam सर्वं Yas Sarvam सर्वं Sarvasamshrayaha. सर्वसंश्रयः 20 सेकेंड सर्व के बाद एक स्पेस बाद में दे देना। ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः। ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः। पूरा श्लोक संश्रये नहीं संश्रयः। ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः। Om Namo ॐ नमो Vishnave विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः। Translation. Om. Salutations again and again to that Vishnu, where all things abide, from whom all things arise, and who is all things, and who is the refuge of all. Om Namo Vishnave Tasmai. ॐ नमो विष्णवे तस्मै Om Namo Vishnave Tasmai. ॐ नमो विष्णवे तस्मै Namastasmai Punah Punaha. नमस्तस्मै पुनः पुनः Namastasmai Punah Punaha. नमस्तस्मै पुनः पुनः Yatra Sarvam Yatas Sarvam यत्र सर्वं Yatra Sarvam Yatas Sarvam यत्र सर्वं यतः सर्वं 1 minute. Yatra Sarvam Yatas Sarvam यत्र सर्वं यतः सर्वं Yatra Sarvam Yatas Sarvam यत्र सर्वं यतः सर्वं Yas Sarvam Sarva Samshrayaha यः सर्वं सर्वसंश्रयः Yas Sarvam Sarva Samshrayaha यः सर्वं सर्वसंश्रयः Om Namo Vishnave Tasmai Namastasmai Punah Punaha. ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः Om
नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः यत्र सर्वं यदः सर्वं सर्वसंश्रयः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः सर्वं यदः सर्वं सर्वसंश्रयः पूरा श्लोक ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यदः सर्वं सर्वसंश्रयः सर्वसंश्रयः ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः ॐ नमो विष्णवे तस्मै नमस्तस्मै यत्र सर्वं यदः सर्वं सर्वसंश्रयः आज सीखा हुआ श्लोक एक बार मेरे से पारायण हुआ ऑल ऑफ यू लिसन केयरफुली वर्स नंबर 20 to 22 पढ़ रहा हूँ commencing from 20 नमोस्तु विष्णवे तस्मै यस्याभिन्नम् इदं जगत् ध्येय स जगताम् आद्यः स प्रसीदतु मे व्ययः वर्स नंबर 21 यत्रोतमेतत् प्रोतं च विश्वम् अक्षर सम्यके आधारभूत सर्वस्य स प्रसीदतु मे हरिः वर्स 22 ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः all of you repeat after me हरे कृष्णा हरे कृष्ण हरे कृष्ण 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 हरे हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम हरे राम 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 हरे हरे